हरिः ॐ आशुष्यजानवृषभो न युध्मा घना घनः क्षोभणश्चर्यणीनाम् सङ्ग्रन्दनो निमिष एक वीरशतगं सेना अजय सागमिन्द्रः सङ्ग्रन्दनेनानि भीषेण जिष्णुनायुकारेण दुश्च्यवनेन धृष्णुना तदिन्द्रेण जयत सह भयुधो नरयिषु हस्तेन कृष्णा स इषु हस्तैः स निषङ्गिभिर्वशीसग्रस्रक्षासयुध इन्द्रो गणेन सगुं दृष्टजित् बृहस्पते परिदीयारथे नरक्षोहमित्रागुम् अपबाधमानः प्रभञ्जन् सेना प्रभृणो युधा जयन्मस्माकमे जे सह मानवग्रह अभिवीरो अभिसत्त्वा जयेत्रमिन्द्ररथमातिष्ठ गोविद अभिगोत्राणि प्रदनाशाणयुध्यो स्माकगं सेना अवतु प्रयुत्सु इन्द्रासन् नेता बृहस्पतिर्दक्षिणायज्ञ पुरयेतु सोमः स्माकं याजिषभस्ता जयन्तु
अस्माकं वीर उत्तरे भवन् पस्मानो देवा अवता हरेषु उद्धर्षय मघवन्मायुधान् युत्सत्वनाम् महानाम् धृष्या यथा सथा अवसृष्टा परापथजर ये ब्रह्म सगोषिता गच्छा मित्रान् प्रवेश मैषाम् कञ्चनोच्छिषः प्रत्यक्षमयेतिनीकु अलमिना कौगितने अनुभविल्तवै बलुनी ने ममुतुति प्रत्यक्षमयेतिनीकु अलमिना कौगितने अनुभविन्दवैया ममुनोति प्रत्यक्षमैतिनीकु अलमिना कौगितने अनुभविन्दवैया बलुनीने ममुनोति కౌగిలి కొండల మీది తపసు సమ్మతి మాటలే మంత్ర జపా
కోట కంభమురాయ మము గను కొని రచ్చు కంభమురాయ గనుడవు తిల్త కుల్ట కంభమురాయ కంబని శ్రీ వెంకటాది కంబ
Estou rindo.